सुदेवाय अथ द्वादशोऽध्याय अर्जुन उवाच एवं सततयुक्ताय भक्तास्तां पर्युपासते ये चाप्यक्षरमव्यक्तं भक्तास्तां पर्युपास श्रीभगवानुमाच मय्यावेश्यमनोमे मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास् ते मे युक्ततमामता एद्वक्षरम् अनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्नि मामेव सर्वभूतं हि क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता, अव्यक्ता हि गतिर्दुःखं देहवक्तिरव्यापते एतु सर्वाणि कर्माणि मयि सन्यस्य मत्परा अनन्नैनैव योगेन मां ध्यायन् न उपासते तेषां समबुद्धर्ता मृत्युसंसारसागरा भवामेन चित्तरात्पार्थ्य मय्यावेशितचेतसां मय्येव मनाधस्व मयि बुद्धिं निवेशय निवसिष्यसि मयेव अथ उज्वनसंशय अथ चित्तं समाधातुं न सक्रोषि मयि स्थिरम् अभ्यासयोगेन ततो मामी छातुन्धनञ्जय अभ्यासेप्यसमर्थोऽसि મકર્મ પરમો ભવ પદર્થમપી કર્માણી કુર્વા સ્થિમ